श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम् नमस्तस्मै भगवते शङ्कराचार्यरूपिणे येन वेदान्तविद्येयम्

तत किं तत किं तत किं तत किं कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्धि जातं मनश्चेन लग्नं गुरोरं घृपद्मे ततक् किं ततक् किं तत किं तथक् किं षडङ्गादिभेदो मुखेशास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति मनश्चेन्न लग्नं गुरो रङ्घ्रिपद्मे तत किं ततक् किं ततक् किं ततक् किम् विदेशेषु मान्यः स्वदेशेषु धन्यः सदाचारवृत्तेषु मत्तो न चान्यः मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततक् किं तत किं तथक् किं तत किम् क्षमामण्डले भूपभूपालवृन्दैः सदा सेवितं यस्य पादारविन्दं मनश्चेन लग्नं गुरोरङ्ग्रिपद्मे ततक्ं तत किं ततक् किं ततक् किं यशो मे गतं दिक्षुदानप्रतापात् जगद्वस्तु सर्वं करे यत्प्रसादात् मनश्चैन्न लग्नौ गुरोरङ्ग्रिपद्मे तत किं तत किं तत किं तत किं न भोगिन योगेन वाजिराजौ न कान्तामुखेनैव वित्तेषु चित्तम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततक् किं तत किं ततक् किं ततक् किम् अरण्येन वा स्वस्य गेहे कार्ये न देहे मनो मनोवर्तते मत्वनघ्ये मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तत क्युं तत क्युं ततक् किं ततक् किं गुरोरष्टकं यः पुण्यदेहि यतिर्भूपतिर्ब्रह्मचारी च गेहि लभेद्वाचितार्धं पदं ब्रह्मसन्यं गुरोरुक्तवाक्ये मनो यस्य लग्नम् श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं नमस्तस्मै भगवते शङ्कराचार्यरूपिणे येन वेदान्तविद्येयम्

तत किं तत किं तत किं तत किं कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्धि जातं मनश्चेन लग्नं गुरोरं घृपद्मे तत किं ततक् किं ततक् किं ततक् किं षडङ्गादिभेदो मुखेशास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति मनश्चेन्न लग्नं गुरो रङ्घ्रिपद्मे गुरोरं किं ततक् किं ततक् किं किम् विदेशेषु मान्यः स्वदेशेषु धन्यः सदाचारवृत्तेषु मत्तो न चान्यः मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तथक् किं तत किं तथक् किं तत किम् क्षमामण्डले भूपभूपालवृन्दैः सदा सेवितं यस्य पादारविन्दं मनश्चेन लग्नं गुरोरङ्ग्रिपद्मे ततक् किं ततक् किं ततक् किं ततक् किं यशो मे गतं दिक्षुदानप्रतापात् जगद्वस्तु सर्वं करे यत्प्रसादात् मनश्चैन्न लग्नौ गुरोरङ्घ्रिपद्मे तत किं तत किं तत किं तत किं न भोगिन योगेन वाजिराजौ न कान्तामुखेनैव वित्तेषु चित्तम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततक् किं तत किं ततक् किं ततक् किं हरण्येन <laughs> वा स्वस्य गेहे कार्ये न देहे मनोवर्तते मत्वनर्घ्ये <laughs> मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तत क्युं तत क्यं ततक्ं ततक्ं गुरोरष्टकं यपठेत् पुण्यदेहि यतिर्भूपतिर्ब्रह्मचारी च गेहि लभेद्वाचितार्धं पदं ब्रह्मसन्यं गुरोरुक्तवाख्ये मनो यस्य लग्नम् श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं नमस्तस्मै भगवते शङ्कराचार्यरूपिणे येन वेदान्तविद्येयम्

तत किं तत किं तत किं तत किं कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्धि जातम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततक् किं ततक् किं ततक् किं ततक् किं षडङ्गादिभेदो मुखेशास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततक् किं तत किं तत किं तत किं विदेशेषु मान्यः स्वदेशेषु धन्यः सदाचारवृत्तेषु मतो न चान्यः मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तत किं ततक् किं तत किं तत किं क्षमामण्डले भूपभूपालवृन्दैः सदा सेवितं यस्य पादारविन्दं मनश्चेन लग्नं गुरोरङ्ग्रिपद्मे तथक् किं तथक् किं तथक् किं तथक् किम् यशो मे गतं दिक्षुदानप्रतापात् जगद्वस्तु सर्वं करे यत्प्रसादात् मनश्चै न लग्नौ गुरोरङ्घ्रिपद्मे तत किं तत किं तत किं तत किं न भोगिन योगेन वाजिराजौ न कान्तामुखेनैव वित्तेषु चित्तं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तत किं ततक् किं तत किं ततक् किम् अरण्येन वा स्वस्य गेहे ना कार्ये न देहे मनो वर्तते मत्वनर्घ्ये मनश्चेन्न लग्नौ गुरोरङ्घ्रिपद्मे तत क्युं तत क्युं ततक् किं ततक् किम् गुरोरष्टकं यः पठेत् पुण्यदेहि यतिर्भूपतिर्ब्रह्मचारी च गेहि लभेद्वाचितार्धं पदं ब्रह्मसञ्ज्ञम् गुरोरुक्तवाख्ये मनो यस्य लग्नम् श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम् नमस्तस्मै भगवते शङ्कराचार्यरूपिणे येन वेदान्तविद्येयम् उद्धृता वेदसागरात् शरीरं सुरूपं तथा वा कलत्रम् यशश्चारुचित्रं धनं मे रुतुल्यम् मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे तत किं ततक् किं तत किं तत किम् कलत्रं धनं पुत्रपौत्रादि सर्वम् गृहं बान्धवाः सर्वमेतद्धि जातं मनश्चेन लग्नं गुरोरं घृपद्मे ततक् किं ततक् किं तत किं ततक् किं षडङ्गादिभेदो मुखे शास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति मनश्चेन्न लग्नं गुरो रङ्घ्रिपद्मे ततक् किं तत किं ततक् किं ततक् किं विदेशेषु मान्यः स्वदेशेषु धन्यः सदाचारवृत्तेषु मत्तो न चान्यः मनश्चेन लग्नं गुरोरङ्ग्रिपद्मे ततक् किं ततक् किं तत किं तत किं क्षमामण्डले भूपभूपालवृन्दैः सदा सेवितं यस्य पादारविन्दम् मनश्चेन लग्नं गुरोरङ्ग्रिपद्मे तत किं तत किं ततक् किं ततक् किं यशो मे गतं दिक्षुदानप्रतापात् जगद्वस्तु सर्वं करे यत्प्रसादात् मनश्चेन लग्नं गुरोरङ्ग्रिपद्मे तत किं तत किं तत किं तत किं न भोगिन योगेन वाजिराजौ न कान्तामुखेनैव वित्तेषु चित्तं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तत किं तथक् किं तथक् किं तथक् किम् अरण्येन वा स्वस्य गेहे न कार्ये न देहे मनो वर्तते मत्वनर्घ्ये मनश्चेन्न लग्नौ गुरोरङ्घ्रिपद्मे तत क्युं तत क्युं तत किं ततक् किं गुरोरष्टकं यः पठेत् पुण्यदेहि यतिर्भूपतिर्ब्रह्मचारी च गेही लभेद्वाचितार्थं पदं ब्रह्मसञ्ज्ञम् गुरोरुक्तवाक्ये मनो यस्य लग्नम् श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं नमस्तस्मै भगवते शङ्कराचार्यरूपिणे येन वेदान्तविद्येयम्

तत किं ततक् किं तत किं तत किं कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्धि जातं मनश्चेन लग्नं गुरोरं घृपद्मे ततक् किं ततक् किं ततक् किं ततक् किं षडङ्गादिभेदो मुखेशास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति मनश्चेन्न लग्नं गुरो रङ्घ्रिपद्मे किं ततक् किं ततक् किं किम् विदेशेषु मान्यः स्वदेशेषु धन्यः सदाचारवृत्तेषु मत्तो न चान्यः मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तत किं ततक् किं किं तत किम् क्षमामण्डले भूपभूपालवृन्दैः सदा सेवितं यस्य पादारविन्दं मनश्चेन लग्नं गुरोरङ्ग्रिपद्मे तत किं तत किं ततक् किं ततक् किं यशो मे गतं दिक्षुदानप्रतापात् जगद्वस्तु सर्वं करे यत्प्रसादात् मनश्चै न लग्नौ गुरोरङ्घ्रिपद्मे तत किं तत किं तत किं तत किं न भोगिन योगेन वाजिराजौ न कान्तामुखेनैव वित्तेषु चित्तम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तत किं ततक् किं तत किं ततक् किम् अरण्येन वा स्वस्य गेहेन कार्ये न देहे मनो वर्तते मत्वनद्ये मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तत क्यं तत क्युं ततक् किं ततक् किं गुरोरष्टकम्यपठेत् पुण्यदेहि यतिर्भूपतिर्ब्रह्मचारी च गेहि लभेद्वाचितार्धं पदं ब्रह्मसञ्ज्ञं गुरोरुक्तवाख्ये मनो यस्य लग्नम् इति श्री श्रीगुर्वाष्टकं सम्पूर्णम्